आज्येन जुहोति अग्नेर्वा एतद्रूपम् यदाज्यम् यदाज्येन जुहोति अग्निमेव तत्प्रीणाति मधुना जुहोति महत्यैवा एतद्देवतायै रूपम् यन्मधो यन्मधुना जुहोति महतीमेव तद्देवतां प्रीणाति तण्डुलैर्जुहोति वसूनां वा एतद्रूपम् यत्तण्डुलाः यत्तण्डुलैर्जुहोति वसूनेव तत्प्रीणाति पृथुकैर्जुहोति रुद्राणां वा एतद्रूपम् यत्पृथुकाः यत्पृथुकैर्जुहोति रुद्रानेव तत्प्रीणाति लाजैर्जुहोति आदित्यानां वा एतद्रूपम् यल्लाजाः यल्लाजैर्जुहोति आदित्यानेव तत्प्रीणाति करम्बैर्जुहोति विश्वेषां वा एतद्देवानागुं रूपम् यत्करम्बाः यत्करम्बैर्जुहोति विश्वानेव तद्देवान् प्रीणाति धानाभिर्जुहोति नक्षत्राणां वा एतद्रूपम् यद्धानाः यद्धानाभिर्जुहोति नक्षत्राण्येव तत्प्रीणाति सक्तुभिर्जुहोति प्रजापतेर्वा एतद्रूपम् यत्सक्तवः यत्सक्तुभिर्जुहोति प्रजापतिमेव तत्प्रीणाति मसोऽस्यैर्जुहोति सर्वासां वा एतद्देवतानागुं रूपम् यन्मसोऽस्यानि यन्मसोऽस्यैर्जुहोति सर्वा एव तद्देवताः प्रीणाति प्रियङ्गुतण्डुलैर्जुहोति प्रियाङ्गाः वै नामैते एतैर्वै देवा अस्मस्याङ्गानि समदधुः यत्प्रियङ्गुतण्डुलैर्जुहोति अश्वस्यैवाङ्गानि सन्दधाति दशान्नानि जुहोति दशाक्षरा विराट् विराट् कृत्स्नस्यान्नाद्यस्यावरुध्यै हरिः ॐ।